ओम रामाय राम भद्राय रामचंद्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः। नमो नमः। नमस्काराः। अयि भो प्रिय मित्राणि, प्रिय छात्राः, अस्मिन् स्नातकोत्तर पाठ्यक्रमस्य ज्योतिष गणितस्य अस्य विषयस्य चतुर्थे पत्रे अष्टादशे पाठे भवतां सर्वेषां स्वागतं वर्तते। अद्य वयं सिद्धांत शिरोमणि नामकस्य सिद्धांत ग्रंथस्य पर्वसंभवतः पाताधिकारान्तं नामकं यत् चतुर्थं पत्रमस्ति तस्य अष्टादशं पाठं पठिष्यामः। अस्मिन् अष्टादशे पाठे वयं आक्षदृक्कर्म इति पठिष्यामः, अस्य ज्ञानं प्राप्स्यामः। खलु आक्षदृक्कर्म पठनेन के लाभाः भविष्यन्ति, अतः उद्देश्यानि अहं क्रमशः वच्मि। अत्र वयं गृहच्छायाधिकारे प्रवेष्टुम् अर्हः भविष्यामः। आक्षदृक्कर्म पठित्वा दृक्तुल्यदृक्सिद्धग्रहयोः मध्ये किम् अन्तरं वर्तते, एवम् अन्तरं कथम् उद्भवति इत्यस्य प्रतिपादने कुशलः भविष्यामः। दृक्कर्मणः भेदोपभेदप्रतिपादनपुरस्सरं गणितीयरीत्या संसाधने चतुरो भविष्यामः, पटुः भविष्यामः। एवमेव इमं पाठं पठित्वा दृक्कर्मोपपत्तिप्रतिपादने वयं कुशलाः भविष्यामः, निपुणाः भविष्यामः। तथैव विशेषतः आक्षदृक्कर्म आनयनं कथं भवति, तस्य साधनं कथं भवति, तस्मिन् कार्ये प्रवीणो भविष्यामः। तथैव भास्करस्य आक्षदृक्कर्मणि किं वैशिष्ट्यं विचारं वर्तते, किं वैशिष्ट्यं दिग्दर्शनं वर्तते, तदपि वयं सम्यक्तया अद्य ज्ञास्यामः। अयेषामपि आचार्याणाम् अन्ये ये आचार्याः सन्ति तान् आचार्यान् अपि वयं ज्ञास्यामः, तथा च तैः उक्तम् आक्षदृक्कर्म विषये यत्किमपि मतं वर्तते तदपि वयं सम्यक्तया ज्ञास्यामः, पठिष्यामः। इदानीमहं परिचयम् अस्य पाठस्य भवतां समक्षे उपस्थापयामि, भवन्तः ध्यानेन शृण्वन्तु। अयि भो छात्राः, अद्य वयम् आक्षदृक्कर्म विषये पठितुं तत्पराः स्मः। भवन्तः सर्वे प्रबुद्धाः, जानन्ति एव ज्योतिषशास्त्रं तु आदेशशास्त्र नाम्ना अपि सर्वत्र विख्यातः अस्ति, अधीतः अस्ति। अस्य आदेशशास्त्रस्य आदेशत्वं तु सर्वदैव ग्रहाधीनं भवति, ग्रहाधीनम् एव एतत् शास्त्रं प्रचलति, प्रसरति, कार्यं कर्तुं सम्भवो भवति। यथा कथितमपि वर्तते अस्माकं सिद्धान्तग्रन्थेषु, ज्योतिषशास्त्रफलं पुराणगणकैः आदेश इत्युच्यते, नूनं लग्नबलाश्रितः पुनरयं तत्स्पष्टतः श्रूयताम्। ते आकाशस्थाः ग्रहाः केन प्रकारेण गणितीयरीत्या सुष्ठुत्वं यान्ति इत्यस्य कृते प्रक्रिया सर्वेषु सिद्धान्तग्रन्थेषु पुस्तकेषु सम्यक्तया प्रतिपादितम् अस्ति, वर्णितमस्ति। अतः वयं प्रथमं तावत् कल्पकुदिनैः कल्पितग्रहभगणाः तदा अहर्गणेन किमित इत्यादिना मध्यमग्रहस्य आनयनं कथं क्रियते, पुनश्च तस्मिन् मध्यमग्रहे मंद शीघ्र फलयोः संस्कारं क्रियते, तदा ते मध्यमग्रहाः स्फुटत्वं यान्ति, स्पष्टत्वं यान्ति। अस्य स्पष्टस्वरूपस्य वर्णनं कथं भवति, स्पष्टस्वरूपं कथं भवति इत्यस्य कृते अपि भवन्तः एतत् चित्रं ध्यानेन पश्यन्तु। अस्मिन् चित्रे भवन्तः यदि ध्यानेन पश्यन्ति तदा ज्ञास्यन्ति मध्यमग्रह साधने उभौ स्वरूपौ विद्यते। प्रथमस्वरूपः सूर्यचन्द्रौ, प्रथमे स्वरूपे सूर्यचन्द्रौ स्तः, तस्मिन् खलु सूर्यचन्द्रौ इत्यत्र केन्द्रसाधनं, भुजकोटिसाधनं, मन्दफलानयनम्, एवमेव मध्यमसूर्यचन्द्रौ मन्दफलानयनम्
फलस्य संयोगेन स्फुटौ सूर्यचंद्रौ आगच्छतः। एवमेव सूर्य चंद्राभ्याम विहाय, सूर्यचंद्रौ विहाय पंच ताराग्रहाः ये सन्ति तेषां साधने प्रथमं केंद्र साधनम्, पश्चात् भूतकोटि साधनम्, मंदफलानयनम्, शीघ्र कर्णानयनम्, शीघ्र फल साधनम्, तथैव मध्य परिधिग्रह योजने सति शीघ्र फल मध्य फल मंद फल स्फुट पंच तारा ग्रहाणां परिज्ञानं भवति। भवन्तः अनेन क्रमेण अनेन चित्रेण सर्वं अवगतवन्तः स्युः इत्यहं मन्ये। पुनः विषयं प्रविशामि, भवन्तः आनन्देन ध्यानेन च विषयं शृण्वन्तु। अस्मिन् क्रमे सूर्यचंद्रौ तु मन्दफलात् एव स्पष्टौ भवतः, शीघ्रोच्चस्याभावात्। परञ्च पञ्चताराग्रहाः मन्दफलशीघ्रफलयोः संस्कारेण स्पष्टौ भवतः, परञ्च एते स्पष्टाः ग्रहाः विभिन्न संस्कारैः संस्कृताः दृक्तुल्याः अर्थात् द्रष्टुं सामर्थ्याः भवन्ति, न तु दृक्सिद्धाः भवन्ति इति अवश्यमेव ध्यातव्यम्। एते स्पष्टाः ग्रहाः विभिन्न संस्कारैः संस्कृताः केवलं दृक्तुल्याः भवन्ति, न तु दृक्सिद्धाः। अतः दृक्तुल्यानां दृक्सिद्धिकरणार्थम् आचार्यैः दृक्कर्मणः चर्चा ग्रन्थेषु विविधस्थलेषु कृता। तथैव भास्करोऽपि ग्रहच्छायाधिकारे दृक्कर्मणः चर्चां करोति। खलु दृक्कर्मणि किं विद्यते, तत् अत्र सर्वम् उपस्थाप्यते। अतः किं नाम दृक्कर्म, दृक्कर्म इत्यनेन किं वयम् अवगच्छामः, अतः तदहं वच्मि। तत्र दृशः सम्बन्धि कर्म दृक्कर्म, येन कर्मणा ग्रहो दृग्योग्यो भवति। अर्थात् वयं चक्षुभ्यां यदा पश्यामः सग्रहः तत्रैव विद्यते, यत्र गणितागतः अस्ति तदेव दृग्योग्यः इति। तत्किल दृक्कर्म कथ्यते आचार्यैः, अर्थात् स्पष्टग्रहाः तु बिम्बोपरिगतकदम्बप्रोतवृत्तसम्पातः उपस्थानगता एव गणितेन समाधिताः। तत्र क्षितिजस्य नियमेन सर्वत्र कदम्बप्रोतत्वाभावात् ग्रहाणां बिम्बोदये स्थानोदयो न भवति, न च स्थानोदयसमये बिम्बोदय भवत्यतः स्थानोदयबिम्बोदयसमयान्तरकालो दृक्कर्मकालः भवति, यथा भास्करः अस्मिन् श्लोके भणति। ध्यानेन भवन्तः शृण्वन्तु। क्रान्तिवृत्तग्रहस्तान्चिह्नं यदा स्यात् कुजेनो तदाखेचरोऽयं यतः श्वेषुणो क्षिप्यते नाम्यते वा कुजात् तेन दृक्कर्मखेटोदयास्ते कृतम्। पुनः अग्रिमं श्लोकं पश्यन्तु। नैव बाणः कुजोऽसौ कदम्बोन्मुखः तत्समुत्क्षेपणं नामनं च द्विधा आयनं चाक्षजं तेन कर्मद्वयं तत्प्रपञ्चः पुनः संविचिन्त्योच्यते। अस्मिन् श्लोके कीदृशं सुन्दरम् उदाहरणं प्रस्तौति भास्करः, भवन्तः ध्यानेन पश्यन्तु। एतद् दृक्कर्मायनाक्षभेदेन द्विविधं भवति, दृक्कर्म अयनभेदेन अक्षभेदेन द्विविधं भवति। अयनवलनवशात् साधितं दृक्कर्म भवति। सैद्धान्तिकदृष्ट्या ग्रहबिम्बोपरिगत ध्रुवप्रोतवृत्तं क्रान्तिवृत्ते यत्र स्पृशति, ध्यानं ददतु, क्रान्तिवृत्ते यत्र यस्मिन् स्थाने स्पृशति स्पर्शं करोति तत्रायन दृग्ग्रहः, कदम्बप्रोतवृत्तं च यत्र लगति तत् गणितागतं स्पष्टग्रहस्थानम्। अतेव ग्रहबिम्बोपरिगत कदम्बप्रोत ध्रुवप्रोतवृत्तयोः यत् क्रान्ति वृत्तीयमन्तरं भवति तदायन दृक्कर्मफलाः, यथा अस्मिन् चित्रे अस्मिन् क्षेत्रे भवन्तः सर्वं द्रष्टुं शक्नुवन्ति। भो प्रियच्छात्राः, भवन्तः यथा अस्मिन् क्षेत्रे प्रदर्शिते चित्रे द्रष्टुं शक्नुवन्ति, अहम् अस्य चित्रस्य परिचयं ददामि। क अर्थात् कदम्बस्थानम्, ध्रुव अर्थात् ध्रुवस्थानम्, ग्र अर्थात् ग्रहस्थानम्, वि अर्थात् ग्रहबिम्बम्, सं न उ यत् अर्थात् नाडीवृत्तं, सं वि च विमण्डलं, ध्र ग्र उ
स्थानो परिगत ध्रुव प्रोत वृत्तम ख विग्रह ग्रहो परिगत कदम्ब प्रोत वृत्तम संग्रह क्रांति वृत्तम ध्रुवेन इत्यस्य आशयः अस्ति बिंबो परिगत ध्रुव प्रोत वृत्तम एवमेव ध्रुवी इत्यस्य संदर्भो भवति बिंबीय द्विज्या ध्रुग्रा इत्यनेन ज्ञायते स्थानीय द्विज्या विया इति स्पष्ट सरम प्रबोधयति विग्रह मध्यम सरम दर्शयति एवमेव ग्र ध्रुवि इति आयन दृक्कर्मज्ञां सिद्ध्यति अस्य कलाः आयन दृक्कर्म कलाः अनेन इव प्रकारेण अक्षांश वसात साधितं दृक्कर्म आक्ष दृक्कर्म भवति ध्यानेन भवन्तः पश्यन्तु अस्यां पंक्तौ आक्ष दृक्कर्म इत्यस्य अर्थः स्पष्यते कथयति आचार्यः अक्षांश वसात अक्षांशेन साधितं स्पष्टं कृतं यद्दृक्कर्म भवति तदेव आक्षदृक्कर्म इति कथ्यते सैद्धांतिक दृष्ट्या सिद्धांत शास्त्राणां यत् मतम् अस्ति तद्दृष्ट्या आयन दृक्कर्म संस्कृत ग्रहोपरिगता अहोरात्र वृत्त क्षितिज वृत्तयोः संपात गत ध्रुव प्रोत वृत्तं नाडी वृत्ते यत्र लगति तद आयन संस्कृत ग्रहोपरि गत ध्रुव प्रोत वृत्तस्य नाडी वृत्ते यदंतरम आक्ष दृक् कर्म कालः पुनः जानन्तु अहोरात्र वृत्त क्षितिज वृत्तयोः संपात गत ध्रुव प्रोतम नाडी वृत्ते यत्र संलग्नो भवति यत्र युतो भवति तत् आयन संस्कृत ग्रहोपरि गत ध्रुव प्रोत वृत्तस्य नाडी वृत्ते यावत् अंतरम स्पष्टं भवति नाडी वृत्ते यावत् अंतरम प्राप्तं भवति तदेव आक्ष दृक् कर्म कालः कथ्यते अस्य एव चर्चा अस्य आक्ष दृक् कर्मणः एव चर्चा अस्मिन् पाठे क्रमशः भविष्यति तद् भवन्तः ज्ञास्यन्ति अस्य पाठस्य यानि पारिभाषिक पदानि सन्ति तानि क्रमशः अहम् अत्र उपस्थापयामि खलु आक्षवलनम् तावत् अस्माभिः ज्ञातव्यं किं नाम आक्षवलनम् तु संस्कृतशास्त्रे व्याकरणे वलसञ्चलनं वलसञ्चलनार्थे धातुः विद्यते वलधातुः अस्ति तस्य संचलने प्रयोगो भवति तो वल संचलने धातुत्वात् वलन शब्दस्य उत्पत्तिः भवति यदि वल इत्यस्य अर्थः संचलनम् अस्ति तर्हि वलनम् इत्यस्य अर्थः चलनं भविष्यत्येव गृहस्थानात् नवत्यंश चापत्रिज्यया निर्मितं वृत्तं ग्रहक्षितिज वृत्तं भवति पुनः ग्रहक्षितिज वृत्तं श्रण्वन्तु गृहस्थानात् अर्थात् यस्मिन् स्थाने ग्रहः भवति नवत्यंश चापत्रिज्यया निर्मितं वृत्तं ग्रहक्षितिज वृत्तं भवति तस्मिन् ग्रहक्षितिज वृत्ते सममण्डल प्राचीतः नाडीमण्डल प्राची यद्दिशि यावच्चलिता तद्दिक् तावद् अक्षवलनं वा ग्रहक्षितिजे समप्रोत ध्रुवप्रोत वृत्तयोः अन्तरम् एव आक्षवलनम् इति कथ्यते अनेन प्रकारेण आयनवलनम् आयनवलनं किं वलनम् इत्यस्य अर्थः तु अस्माभिः ज्ञातमेव तर्हि आयनवलनं किं ग्रहक्षितिजे अर्थात् ग्रहस्य क्षितिजे ग्रह यत्र विद्यते तस्य क्षितिजस्थाने नाडीमण्डल प्राचीतः क्रांतिमण्डल प्राची यद्दिशि यावच्चलिता तद्दिकं तावत् अयनं वलनं कथ्यते एवमेव शरः शरः इत्यस्य कोऽर्थः कथयति आचार्यः ग्रहबिम्बस्थानयोः अन्तरं ध्रुवप्रोते शरः भवति अर्थात् ध्रुवप्रोते ग्रहबिम्ब तस्य स्थानयोः यत् यावत् अन्तरं भवति तदेव सः एव शरः इति कथ्यते आयन दृक्कर्म खलु आयन दृक्कर्म किं भवति ध्रुवप्रोत कदम्बप्रोतयोः अन्तरम् अर्थात् ध्रुवप्रोतस्थानात् कदम्बप्रोतस्थानयोः मध्ये यावत् अन्तरं भवति क्रान्तिवृत्ते दृक्कर्मकलाः भवन्ति तदेव
तदेव अंतरम क्रांतिवृत्ते दृक् कर्म कला इत्यनेन अभिहितः अस्ति। क्रांतिवृत्तम किम नाम खलु क्रांतिवृत्तम वदन्ति ध्रुवस्थानात् जिनांसैः, जिनाः खलु चत्वारिंशत् भवन्ति, जिनांसैः अर्थात् चत्वारिंशत् अंशैः। तो ध्रुवस्थानात् कदम्बतारा चतुर्विंशति अंशैः भ्रमति, तस्मात् कदम्बस्थानात् नवत्यंशैः कृतं वृत्तं रास्यादि परिमाण परिचायकं क्रांतिवृत्तं भवति। क्रांतिवृत्तस्य पुनः परिचयं श्रुण्वन्तु। ध्रुवस्थानात् यस्मिन् स्थाने ध्रुवतारा भवति, ध्रुवस्थानं भवति, तस्मात् चतुर्विंशतिः अंशैः कदम्बतारा चतुर्दिक् सर्वथा भ्रमते। तस्मात् कदम्बस्थानात् नवत्यंशैः कृतं वृत्तं, नवत्यंशैः इतोऽपि कृतं वृत्तं रास्यादि परिमाण परिचायकं एव तस्तदेव क्रांतिवृत्तं भवति। खलु ध्रुवप्रोतं किम्? यस्मात् स्थानात् यत् वृत्तं क्रियेते तस्य तत् प्रोत संज्ञा भवति। बारं बारं वयं श्रुण्मः प्रोत प्रोत, खलु कोऽर्थस्य शब्दस्य? तदेव अत्र स्पष्यते। यस्मात् स्थानात् यद् वृत्तं क्रियते, यस्मात् स्थानात् वयं वृत्तनिर्माणं कुर्मः तस्य स्थानस्य एव प्रोत संज्ञा भवति। यथा ध्रुवस्थानात् कृतं वृत्तं ध्रुवप्रोत वृत्तं, कदम्बस्थानात् कृतं वृत्तं कदम्बप्रोत वृत्तं, तथैव च समस्थानात् कृतं वृत्तं समप्रोत वृत्तं इति संज्ञा शास्त्रे निगदिता अस्ति, कथिता अस्ति। एवमेव वयम् आगामी चक्रे अस्य स्पष्टीकरणं ज्ञास्यामः। यथा अस्मिन् चित्रे पश्यन्तु, क्षितिजं क्षितिजवृत्तं दत्तमस्ति, विमण्डलं दत्तमस्ति, क्रांतिवृत्तं दत्तमस्ति। तर्हि ग्रग्र इत्यस्य अर्थः भवति अत्र अस्मिन् चित्रे आक्ष दृक् कर्म कला, स्थाग्र इत्यस्य अर्थो भवति आयन दृक् कर्म कला। इदानीं वयम् अस्य आक्ष दृक् कर्मणः साधनार्थं वयं ग्रंथमतं पठामः, भवन्तः ध्यानेन श्रुण्वन्तु। स्फुटा स्फुट क्रांति जयोः चरार्थयोः सामान दिकत्वेंतरयोग जासवः पलोद्भवाख्या भनभः सदांशरे महत्याल्पे यदि वास्युः अन्यथा स्फुटेषु आक्षवलनेन हतो विभक्तो लम्बज्यया रविहतो क्षभया हतो वा लब्धं हतं त्रिभगुणेन हतं द्युमौर्व्या स्युहुवासवः पलभवा अथ तैः शरैः तु। पुनः आगामी श्लोकं पश्यन्तु। याम्योत्तरे क्रमा विलोम विधान लग्नं खेटात् कृतान्य फलात् उदयाक्ष लग्नं सौम्ये क्रमेण विपरीत मिषैतु याम्ये भार्धाधिकात् खचरतोस्त विलग्नमेवम्। अस्य श्लोकस्य इदानीम् अहं भवतां समक्षे सरलार्थं स्पष्टयामि। ग्रहस्य स्पष्ट क्रांतेः क्रांतेश्चरार्धे साध्ये यदि सुस्पष्टा क्रांतिः तुल्यदित्वे स्यात् तदा चरार्धयोः अंतरं कार्यम्। कदा चरार्धयोः अंतरं कार्यम्? यदा सुस्पष्टा क्रांतिः तुल्यं स्यात्। यदि भिन्न दिक्त्वे स्यात् तदा योगः कार्यः। यदा तुल्यत्वं स्यात् तदा अंतरं कार्यं, यदा भिन्नं स्यात् तदा योगः कार्यः। अनेन प्रकारेण ये असवः प्राप्स्यन्ते भवन्ति आगच्छन्ति तदा ते अक्षोद्भवाः इति कथ्यन्ते। ग्रहस्य नक्षत्रस्य वा यदा महाश्चरः तदैवं सेयम्। महाश्चरं यत् कथ्यते तदेव इदमेव। यदाल्पः तथा अन्यभावा पलवोद्भवासवः साध्याः। ग्रहस्य स्पष्टः सरोक्ष जवलनेन शंगुण्य लंबज्जया भाज्या पलभा एव शंगुण्य द्वादशभिः भाज्यः। यत् फलम् अवाप्यते एतत् सर्वं कृत्वा यत् फलं वयं प्राप्नुमः तत् एव त्रिज्यया संगुण्य पुनः त्रिज्यया गुणनं कार्यं, द्विज्यया भाजते द्विज्यया भाजनं कार्यं, सति यत् फलं पलोद्भवः
असवः भवन्ति असवः प्राप्स्यन्ते पूर्वे कृतायन दृक्कर्मकं ग्रहं रविं प्रकल्प्य रवेः कल्पनां कृत्वा तैः फलोद्भवासुभिः लग्नं साध्यम्। एकम एकम शब्दं ध्यानेन श्रुण्वन्तु। यदि गृहस्य याम्यः शरः दक्षिणः शरः भवति तदा क्रमविलग्नं भवति। क्रमविलग्नं कदा भवति? यदा गृहस्य याम्यः शरः भवति। यदि सौम्यः तदा विलोम लग्नं साध्यम्। अनेन प्रकारेण ग्रहस्य उदय लग्नम् आगच्छति। पुनः तमेव ग्रहं सभार्ध रवि प्रकल्प्य तैः आसुभिः उत्तरे शरे यत्क्रम लग्नं तथा च याम्ये विलोमं क्रियते तद् ग्रहस्य अस्त लग्नम् इति। एतत् सरलार्थं ज्ञात्वा वयम् इदानीम् उत्पत्तिं ज्ञास्यामः। यथा वयं सर्वे जानीमः, भवन्तः छात्राः प्रबुद्धाः सन्ति, भवन्तः सर्वे जानन्ति एव यत् अक्षांशवशात् साधितम् एव दृक्कर्मो आक्षदृक्कर्म इति कथितः। गोलीयस्वरूपं चेत् पश्यामः, तदा आयन दृक्कर्माः कृतग्रहोपरिगतम् अहोरात्रवृत्त क्षितिजवृत्तयोः सम्पातगत ध्रुवप्रेत ध्रुवप्रोतनाडी वृत्ति यत्र लगति तत् आयन संस्कृत ग्रहोपरिगत ध्रुवप्रोत वृत्तस्य नाडी वृत्ते यदंतरं भवति तत् आक्षद्रक्कर्मकालः भवति। पुनः आक्षद्रक्कर्मकालस्य परिभाषां भवन्तः ध्यानेन पठन्तु। पुनः अस्मिन् चित्रे विशदरूपेण क्रमशः पश्यन्तु। अस्य चित्रस्य परिचयम् इदानीम् अहं भवन्तं कारयामि। अर्थात् कदम्बस्थानं, स्थार्थात् ग्रहस्थानं, ध्रुवर्थात् ध्रुवस्थानं, स अर्थात् समस्थानं, ग्रार्थात् विमण्डले ग्रहः, उ अ ग्र इत्यस्य अर्थो भवति अहोरात्रवृत्तम्, श उ स्था स इत्यस्य अत्र वर्णनं भवति क्षितिजवृत्तम्, गो त भ द इत्यनेन ज्ञायते नाडीवृत्तम्, गोस्थः इत्यनेन ज्ञायते क्रांतिवृत्तम्, ध्रुग्रद ग्रहो परिगत ध्रुवप्रोत वृत्तस्य ज्ञानं भवति, कग्रस्था इत्यनेन ग्रहो परिगत कदम्बप्रोत वृत्तस्य परिज्ञानं भवति, अस्था इत्यनेन स्फुट सरस्य ज्ञानं क्रियते, ध्रु उत इत्यनेन क्षितिज अहोरात्रवृत्तयोः संपातगतं ध्रुवप्रोत वृत्तस्य परिज्ञानं भवति, अस्था उ इत्यनेन आक्षवलनं परिज्ञायते, उ अस्था इत्यनेन लम्बांशकोणः प्रदर्शितः, आ उस्था इति नवत्यंश सूचकः, आ उस्था लम्बांशकोणं सूचयति। अस्मिन् क्षेत्रे आ उस्था ज्यायाम् आस्था ज्या लभ्यते। ध्यानेन पश्यन्तु, आ उस्था या ज्या अस्ति तस्यां ज्यायाम् अस्था ज्या लभ्यते, तदा अस्था उ ज्यायां किमिति इति अनुपातं क्रियते। अत्र भवन्तः शर्मं द्रष्टुं शक्नुवन्ति। पुनश्च ध्रु त थ ध्रु उ अ इत्यनेन त्रिभुजयोः शाखाः अस्मात् अन्यो अनुपातः क्रियते। पूर्वस्मिन् अन्यः अनुपातः कृतः, इदानीम् अन्योनुपातः क्रियते। यदा ध्रु आज्यायाम् उ आज्या लभ्यते तदा ध्रुभ ज्यायां किमिति? अस्मिन् अनुपाते सति ज्या उ आज्या ध्रुभ, ज्या ध्रु अ, ज्या उ आ त्रिज्या, बिम्बीय द्विज्या। अत्र वर्तमान समीकरणे अस्मिन् आ उ स्थाने समीकरणस्य मानम् उत्थापनेन स्पष्टसरः ज्या आक्षवलनज्या एव त्रिज्या, लम्बज्या, बिम्बीय द्विज्या, ताभा अर्थात् आक्षदृक्कर्मासवः, अस्यैव चापं दृक्कर्मकलाः भवन्ति। अस्मिन् समीकरणे अक्षक्षेत्राणां साहाय्येन अक्षवलनज्यास्थाने पलबाभुजः, लम्बज्यास्थाने द्वादशाङ्गुलशङ्कुकोटिः, तत्रापि अस्य फलम् आक्षदृक्कर्मासवः एव सिद्ध्यन्ति। पुनः जानन्तु, अस्यैव यच्चापं निर्मितं भवति तदेव दृक्कर्मकला सूचको भवति।
अस्मिन् समीकरणे यत्रस्माभिः पूर्वस्मिन् समीकरणं कृतं तस्मिन् अक्षक्षेत्राणां साहाय्येन अक्षक्षेत्राणां माध्यमेन अक्षवलनज्जस्य ज्यायाः स्थाने पलभाभुजः तथैव लम्बज्जा स्थाने द्वादशाङ्गुलसङ्कुकोटिः तत्रापि अस्य फलं एतेषां सर्वेषां फलम् आक्षदृक्कर्मासवः इति कथ्यन्ते इति सिद्ध्यति। अयि भो प्रियच्छात्राः भवन्तः एतत् सर्वं परिज्ञाय निश्चयेन आक्षदृक्कर्म कर्तुं सक्षमः भविष्यन्ति। इदानीम् अहं पुनः सारांशरूपेण एकवारं पाठं संस्मारयामि। वयम् अधीतवन्तः ज्ञातवन्तः किं ज्ञातवन्तः मन्दशीघ्रफलादि संस्कृताः ग्रहाः दृक्तुल्याः भवन्ति। यद्ग्रहाणां मध्ये मन्दफलसंस्कारो भवति शीघ्रफलसंस्कारो भवति तेन संस्कारेण सम्पन्नाः ग्रहाः केवलं दृक्तुल्याः एव कथ्यन्ते न तु दृक्सिद्धाः अर्थात् तत्र समीपे आगच्छन्ति न तु प्रामाणिकाः भवन्ति। एवमेव द्रक्तुल्यग्रहाणां दृक्सिद्धीकरणार्थं वयं दृक्तुल्यग्रहान् प्राप्तवन्तः। इदानीं दृक्सिद्धीकरणार्थं किं करणीयं तर्हि वदति यदि ग्रहाणां दृक्सिद्धीकरणीयम् अस्ति चेत् दृक्कर्मणः संस्कारः विशेषः क्रियते अर्थात् दृक्तुल्ये ग्रहे दृक्सिद्धीकरणार्थं दृक्कर्मणः संस्कारः विशेषरूपेण अपेक्षितः भवति। दृक्कर्मणः संस्कारोपरान्ते एव ग्रहः दृक्तुल्यतः दृक्सिद्धिम् आप्नोति। एवमेव वयं ज्ञातवन्तः समेषां दृक्प्रत्ययकारकघटनानां दृक्सिद्धिकरणार्थं दृक्कर्मणः संस्कारः क्रियते न एव तत्र अपि तु अत्रापि समेषां दृक्प्रत्ययकारकघटनानां यानि ये घटकाः सन्ति तेषां सर्वेषां घटकानां परिज्ञानाय दृक्प्रत्ययकारकार्थं दृक्सिद्धिकरणार्थं दृक्सिद्धित्वं प्राप्तुं वयं दृक्कर्मसंस्कारं कुर्मः। तेन दृक्कर्मणा संस्कारेण एव दृक्सिद्धित्वं भवति दृक्सिद्धित्वं प्राप्यते यथा भास्करः कथयति। ध्यानेन भवन्तः शृण्वन्तु भास्करस्य इदं कथनं नक्षत्र ग्रहयोगेषु ग्रहस्थोदयसाधने शृङ्गोन्नतौ तु चन्द्रस्य दृक्कर्मात् इदं स्मृतं। पुनः जानन्तु दृक्कर्मणः भेदद्वयं प्राप्यते। दृक्कर्मणः द्वौ भेदौ प्रचलितौ स्तः अयनभेदः अक्षभेदश्च अनयोः एव अनुरोधेन स्पष्टदृक्कर्मणः संसाधनं क्रियते। आक्षदृक्कर्मसाधनावसरे यदा वयं ग्रहस्य आक्षदृक्कर्मसाधनं कुर्मः तस्मिन् काले यस्समीकरणम् अस्माभिः पूर्वस्मिन् ग्रन्थे पाठे प्रतिपादितं तस्य समीकरणस्य तस्मिन् समीकरणे आक्षवलनज्जास्थाने पलभाभुजः लम्बज्जास्थाने च द्वादशाङ्गुलशङ्कुः कोटिः स्थापनेन आक्षदृक्कर्मासवः एव सिद्ध्यन्ति। पुनः जानन्तु आक्ष्मवलनज्जास्थाने किं स्थापनीयं पलभाभुजः लम्बज्जास्थाने किं स्थापनीयं द्वादशाङ्गुलशङ्कुकोटिः अनयोः स्थापनेन क्रमशः आक्षदृक्कर्मासवः प्राप्स्यन्ते। एवमेव अग्रेपि कथ्यते भास्करोक्तो दृक्कर्मणः दोषः आचार्यकमलाकरः स्वकृतसिद्धान्ततत्त्वविवेके प्रतिपादयति। भवतु नाम यत् भास्करेण यत् यः कोऽपि दोषः स्थापितः सदोषः आचार्यकमलाकरः स्वग्रन्थे सिद्धान्ततत्त्वविवेके नामके ग्रन्थे सर्वं स्पष्टयति प्रतिपादयति। मन्ये भवन्तः अनेन पाठेन आक्षदृक्कर्म इति विषयम् अवगतवन्तः ज्ञातवन्तः। नमो नमः शुभाशयाः।